नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं वराह महापुराणस्य विषये आलोचनां कुर्मः। सर्वे भवन्तः जानन्ति यत् एतद् वराह महापुराणं भगवान् व्यासदेवः एव अरचयत्। भगवान् विष्णुः मानवकल्पे वराह महापुराणं प्रोवाच। मत्स्य महापुराणानुसारं भगवान् विष्णुः पृथिवीदेव्याः समक्षं महावराह माहात्म्यम् उवाच। वराह महापुराणे 24,000 श्लोकाः सन्ति। वराह महापुराणस्य भागद्वयं वर्तते, पूर्वभागः उत्तरभागः इति। वराह महापुराणं भगवद्विष्णोः माहात्म्यं प्रतिपादयति। सम्प्रति उपलभ्यमाने वराह महापुराणे 17,000 श्लोकाः एव उपलभ्यन्ते। वराह महापुराणे 218 अध्यायाः सन्ति। वराह महापुराणस्य 2 पाठौ भवतः। इत्युक्ते वराह महापुराणस्य 2 पाठौ इदानीम् उपलभ्येते। तौ 2 पाठौ भवतः यथा नंबर 1 दाक्षिणात्य पाठः, नंबर 2 गौड़ीय पाठः इति। वराह महापुराणस्य 2 पाठाभ्यां गौड़ीय पाठः महत्वपूर्णः भवति। कोलकातातः एशियाटिक ग्रंथालय द्वारा यह पाठः प्रकाशितः अस्ति। तस्मिन् पाठे 10,700 श्लोकाः उपलभ्यन्ते। वराह महापुराण दृष्ट्या 12 व्रतेन सह विष्णोः अवतारस्य संबन्धः वर्तते। वराह महापुराणानुसारं मार्गशीर्ष शुक्ल द्वादश्याः नाम मत्स्य द्वादशी भवति। वराह महापुराण दृष्ट्या पौष द्वादश्याः नाम कूर्म द्वादशी भवति। वराह महापुराण दृष्ट्या माघस्य शुक्ल द्वादश्याः नाम वराह द्वादशी भवति। वराह महापुराण दृष्ट्या फाल्गुन द्वादश्याः नाम नृसिंह द्वादशी अस्ति। वराह महापुराण दृष्ट्या चैत्र शुक्ल द्वादश्याः नाम वामन द्वादशी भवति। वराह महापुराण दृष्ट्या वैशाख शुक्ल द्वादश्याः नाम परशुराम द्वादशी भवति। वराह महापुराण दृष्ट्या ज्येष्ठ शुक्ल द्वादश्याः नाम राम द्वादशी भवति। वराह महापुराण दृष्ट्या आषाढ़ शुक्ल द्वादश्याः नाम कृष्ण द्वादशी भवति। वराह महापुराण
दृष्ट्या श्रावण शुक्ल द्वादश्याः नाम बुद्ध द्वादशी अस्ति। वराह महापुराणानुसारं भाद्रपद शुक्ल द्वादश्याः नाम कल्की द्वादशी भवति। वराह महापुराणानुसारं आश्विन शुक्ल द्वादश्याः नाम पद्मनाभ द्वादशी भवति। नचिकेतोपाख्यानं वराह महापुराणे वर्तते। यम नचिकेतसोः संवादाः वराह महापुराणे विद्यते। कठोपनिषदाः कथया सह वराह महापुराणस्य यम नचिकेतसोः उपाख्यानं साम्यत्वं भजते। सांबः त्रीणि सूर्यमन्दिराणि स्थापयामास। वराहमहापुराणे सांबस्थापितानां त्रयाणां सूर्यमन्दिराणाम् उल्लेखाः कृताः। वराहमहापुराणं वैष्णवपुराणं भवति। रामानुज संप्रदायेन स्वीकृतस्य नारायण परमेश्वरस्य विषयाः वराहमहापुराणे आलोचिताः। चतुर्वर्ग चिंतामणि दानसागरयोः ग्रंथयोः वराहमहापुराणात् श्लोकाः उद्धृताः सन्ति। कल्पतरुकाराः वराहमहापुराणात् व्रतविषयकान् 150 श्लोकान् उद्धरत्। वराहमहापुराणस्य कालः नवम-दशम शतकयोः अन्तराले आसीत्। कल्पतरुकाराः वराहमहापुराणात् श्राद्धविषयकान् 40 श्लोकान् उद्धरत्। सर्वेषाम् 18 महापुराणानां कर्ता व्यासदेवः अस्ति। सर्वेषाम् 18 उपपुराणानां कर्ता व्यासदेवः भवति। 18 महापुराणानि सन्ति। 18 उपपुराणानि सन्ति। अद्य वराहमहापुराणस्य विषये वयम् आलोचनां कृतवन्तः। एतावत् पर्यन्तं महापुराणानाम् आलोचना अस्माभिः कृता। श्वः देवी भागवत उपपुराणस्य आलोचनां करिष्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।